शोधपत्राणां लेखकाः अनेक पुरस्कारभाजाः शोधमार्गनिर्देशको अपि वर्तन्ते। तानहं सम्प्रार्थये अलङ्कर्तुं वेदिकाम् इति। अस्मिन् सत्रे सत्राध्यक्षरूपेण अस्माकम् आह्वानम् अङ्गीकृत्य अत्र समागताः सन्ति आचार्य वी.एस्. विष्णुभट्टाचार्युलु महोदयाः। एते आगमादिशास्त्रनिपुणाः, अस्मिन्नेव विश्वविद्यालये दर्शनसङ्खाय प्रमुखाः, आगमविभाग अध्यक्षाः, तिरुमलतिरुपतिदेवस्थानस्य आगमपण्डिताः, विविधैः पुरस्कारैः पुरस्कृताः इति तान् अहम् अनुरुन्धे अत्र आगत्य अलङ्कर्तुं वेदिकाम्। अस्य सत्रस्य धन्यवादसमर्पणार्थं समागतेभ्यः डॉक्टर नागराज भट्ट महोदयेभ्यः स्वागतं व्याहरामि। आगत्य अलङ्कर्तुं मञ्चम्। एते अस्मिन्नेव विश्वविद्यालये अद्वैतवेदान्तविभागे उपाचार्याः भवन्ति। प्रस्तुत्यर्थं समागतेभ्यः श्री कृष्णपण्डा रुयीदास महोदयेभ्यः तथा डॉक्टर यशस्वी महोदयेभ्यश्च अलङ्कर्तुं वेदिकाम् इति प्रार्थये। अधुना अहं सम्प्रार्थये आचार्य बनमाली बिस्वाल महोदयं कुञ्चिकाभाषणेन अस्मान् अनुगृह्णन्तु। Lighters. नीलाचल निवासाय नित्याय परमात्मने सभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। न वेङ्कटेशं अनाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश सीद प्रसीद प्रिय वेङ्कटेश यच्छ प्रयच्छ। संगोष्ठ्याः केन्द्रीयः विषयः वर्तते संस्कृतशास्त्रेषु लिप्यध्ययनेषु च समकालिकशोधप्रवृत्तयः। अत्र मुख्यतः विषयद्वयं लिखितं वर्तते। पाण्डुलिपिविज्ञानं भारतीयज्ञानप्रणाली च। आदौ मया चिन्तितमासीत् पाण्डुलिपिविज्ञानम् अधिकृत्य किञ्चित् वक्तव्यं, परन्तु महोदयाः सोमनाथ दास महोदयाः यदा उक्तवन्तः पाण्डुलिपिविज्ञाने महान्तः विद्वांसः प्रोफेसर श्रीनिरुद्धदास महोदयाः, डॉक्टर राणा महोदयाः, ममता दास महोदयाः एते सर्वे आगच्छन्ति, तर्हि मया विषयः परिवर्तितः। तो समग्र भारतीयज्ञानप्रणालीम् अधिकृत्य एव किञ्चित् वक्तव्यम्। तर्हि मया एकः विषयः स्वीकृतः, केमिस्ट्री एंड मेटालर्जी इन संस्कृत। आदौ आङ्ग्लभाषया सः विषयः प्रस्तुतः। मया पुनः चिन्तितं यत् अत्र संस्कृतविषये एव
संस्कृतभाषया एव वक्तव्यम् इति धिया पुनः किञ्चित् संस्कृतीकरणं तस्य मया कृतमस्ति। भारतीयपरम्परानुसारं ज्ञानं स्थूलरूपेण त्रिधा विभज्यते: ज्ञानं, विज्ञानं, संज्ञानं च। सांख्ययोगन्यायवैशेषिकादि दार्शनिकविषयाणां ज्ञाने अन्तर्भावः, ज्योतिष आयुर्वेद शिल्पादि विषयाणां विज्ञाने तथा व्यवहार धर्मादि विषयस्य च संज्ञाने अन्तर्भावः विद्यते। अद्यत्वे वैज्ञानिकी प्रगतिः आकाशं स्पृशन्ती वर्तते। विज्ञानेन जीवनं कियत् प्रभावितमिति चर्चायाः इदानीम् आवश्यकता न वर्तते। आधुनिकतम वैज्ञानिकाविष्काराणां भावनानां च सुप्रभाव कुप्रभावौ अस्माकं जीवनोपरि अनुदिनं प्रतिफलतः। मानवजीवन परिप्रेक्ष्ये आधुनिक प्रगतिप्रसंगे च विज्ञानतन्त्रस्य सुफल कुफलयोः तुलनात्मकं विश्लेषणं क्रियते चेत् सुफलस्य आधिक्यमेव अनुभूतिः जायते। संस्कृते विज्ञानमिति इदानीन्तनानां संस्कृतज्ञानाम् उद्घोषणं वर्तते। NEP 2020 मध्ये एतस्य विषयस्य महान् आदरः भवति। एतादृशं चिन्तनमेव अस्माकं जागरूकतां निर्दिशति। वेदः संस्कृतवाङ्मयस्य उपलब्धलिखितसामग्रीषु प्राचीनतमं स्थानं स्वीकरोति। वेदेष्वपि ऋग्वेदस्य प्राचीनत्वं वरीवर्तीति सर्वस्वीकृतं तथ्यं वर्तते। सम्पूर्णवैदिकवाङ्मये संस्कृतवाङ्मये च यत्र तत्र विविधानि वैज्ञानिकतत्त्वानि समुपलभ्यन्ते। अद्यत्वे बहूनि एतादृशानि उद्भावनानि दृष्टिपथम् आयान्ति, येषाम् अस्तित्वं वैदिकवाङ्मये उपलब्धम् आसीदिति अध्ययनात् शोधाच्च ज्ञायते। संस्कृतवाङ्मयेपि इमानि सर्वाणि वैज्ञानिकतत्त्वानि सन्ति इत्यत्र न सन्देहस्य अवकाशः। अमरकोशे ज्ञानविज्ञानयोः परिभाषा सम्प्राप्यते। मुख्ये धीर्ज्ञानमन्यत्र विज्ञानं शिल्पशास्त्रयोः इत्येतत् परिभाषानुसारं मुख्यविषयिणी विद्या ज्ञानमस्ति, शिल्पशास्त्रसम्बन्धिनी विद्या च विज्ञानमिति ज्ञायते। अद्यत्वे बहवो जनाः वैज्ञानिकाः वा संस्कृतं धार्मिकविधिविधानोपयोगी स्वीकुर्वन्ति। केवलं धार्मिकविधिविधानोपयोगी संस्कृतमिति केचन वदन्ति, किन्तु संस्कृते एतादृशं किमपि नास्ति। संस्कृतं सर्वविधैः ज्ञानैः विज्ञानैश्च समृद्धमस्ति। ये एतस्याः भाषायाः संस्कृतवाङ्मयस्य वा आलोचनां कुर्वन्ति, तेषाम् एतस्याः भाषायाः विषये वस्तुनि ज्ञानं नास्ति। आध्यात्मिकता विषये तु अस्माकं भारतीयविदुषां मनीषिणां ज्ञानं वर्तते एव निश्चप्रचं, किन्तु तेषां विदुषां विज्ञानविषये ज्ञानं नास्ति, नासीद् वा इति वक्तुं न शक्यते। अस्माकं प्राचीनानां विदुषां गणित, ज्योतिष, चिकित्सा, भौतिकी, रसायन, वनस्पति, जीवविज्ञान, भूगर्भविज्ञान, यन्त्रविज्ञान, तत्र विज्ञानं सर्वत्र अन्वितं भवति। वनस्पति, जीव, भूगर्भ, यन्त्र प्रभृति विज्ञानानां महताम् आविष्काराणां च विषये महत् ज्ञानम् आसीत्। आधुनिकैः वैज्ञानिकैः विज्ञानस्य याः शाखाः अवलम्बिताः, प्रायः सर्वाः ताः शाखाः प्राचीनैः भारतीयैः महामनीषिभिः पोषिताः, समर्थिताश्च।
आदिकालादेव विज्ञानस्य विकासो बरिवर्ति तस्य विकासस्य एव परिणामो अस्ति यद् अद्यतनीयाः वैज्ञानिकाः अन्ये जनाः वा विज्ञानस्य एतावत् ज्ञानं प्राप्तवन्तः। विज्ञानस्य सम्यक् अध्ययनाय एव वैज्ञानिकाः विज्ञानं नैकेषु भागेषु विभक्तवन्तः। यथा भवन्तः जानन्ति आधुनिकविज्ञानं विज्ञानस्य काश्चन महत्त्वपूर्णाः शाखाः यताः भवन्ति। भौतिकविज्ञानं, रसायनविज्ञानं, प्राणिविज्ञानं, वनस्पतिविज्ञानं, भूगर्भविज्ञानं, खगोलविज्ञानम् इत्यादि, अन्तरिक्षविज्ञानम् एवञ्च। विषय उपस्थापनात् पूर्वमेव प्राचीने संस्कृतवाङ्मये विज्ञानस्य कीदृशी स्थितिरासीदिति संक्षेपेण विज्ञापयितुम् उच्यते। खगोलविज्ञानं, गणितविज्ञानं च कथमासीत्। तैत्तिरीयम्, आरण्यकं, तैत्तिरीयसंहिता च सूर्यं जगतः आधारं स्वीकुरुतः। आर्यभट्टः एतत् प्रतिपादितवान् यत् पृथिवी स्वकीय अक्षेषु भ्रमति। सः सूर्योपरागरहस्यं, चन्द्रोपरागरहस्यं च जानाति स्म। सः गोलपादे ग्रन्थे वदति, छादयति शशि सूर्यं शशीनं महती च भूच्छायाः। सः गणितीयं शून्यं तथा दशमिलपद्धतिं च उद्भावितवान्। सः इत्युक्ते आर्यभट्टः आसन्नं वृत्तपरिणामं वैल्यू ऑफ पाई अपि उद्भावितवान्। तस्य मते सः 4+100 तथा सहस्राणाम् अयुतद्वयं विस्कम्भकस्य एवं तत्र संख्या निर्दिष्टा वर्तते। पाई यस्य डायामीटर् 20,000 इति भवति। भास्कराचार्यः द्वितीयः गणिते लीलावतीसूत्रं रचितवान्। सः सिद्धान्तशिरोमणौ अङ्कुजन्त्रमपि वर्णयति। एवं भौतिकविज्ञानविषये ऋग्वेदः तत्र प्रतिपादयति। प्रथमे मण्डले एकेन निमेषार्धेन सूर्यस्य गतिं स्थिरीकरोति ऋग्वेदः। सूर्यः निमेषार्धेन योजनानां सहस्रं द्वे शते च योजने 2202 योजनानि तत्र सर्व मिलित्वा 1,86,000 माइल एवं क्रमते सूर्यः निमेषार्धेन। तैत्तिरीयोपनिषद् ब्रह्मानन्दवल्यां प्रथमे अनुवाके अपि एतत् तथ्यं प्रतिपादितं वर्तते यत् आत्मा आकाशं जनयति, आकाशः वायुं, वायुः अग्निं, अग्निः जलं, जलं च पृथिवीं जनयति। वैशेषिकदर्शनस्य प्रवर्तकः महर्षि कणादः परमाणुसिद्धान्तं प्रवर्तितवान्। कारणभावात् कार्यभावं तथा कार्याभावाच्च कारणाभावम् इति सिद्धान्तं सः प्रतिपादितवान्। एवमेव कणादः विविधान् भौतिकनियमान् सम्यक् अवगच्छति स्म, उपदिशति स्म। अगस्त्यसंहिता विद्युतः उत्पत्तिं वर्णयति। महर्षिः अगस्तिः सर्वप्रथमं बैटरीं निर्मितवान् इति तथ्यं प्रमाणितं वर्तते। अगस्त्य बैटरी इति कान्सेप्ट् वर्तते। बृहत्संहिता इन्द्रधनुषः स्वरूपं निरूपयति। एवं वनस्पतिविज्ञानविषये महाभारतस्य शान्तिपर्व वनस्पतिविज्ञानं प्रतिपादयति। श्रीमद्भागवतं जीवविज्ञानं निरूपयन् जीवान् अजीवेषु श्रेष्ठान् स्वीकरोति। वराहमिहिरः बृहत्संहितायां वदति यत् शिशिरे अजातशाखान्, हिमागमे जातशाखान्, वर्षागमे च शुष्कन्धान् पादपान् प्ररोपयेत्। आचार्यः पराशरः वृक्षायुर्वेदे वृक्षाणां 4 प्रकारान् निर्दिशति: वनस्पतिं, द्रुमं, लतां, गुल्मं च। तत्र विविधवृक्षरोगान् अपि तथा तेषां चिकित्साविधिम्
उपदिशति। चिकित्साविज्ञानविषये आयुर्वेदः प्रसिद्धः। चरकसुश्रुतौ चिकित्साविज्ञानस्य महन्तौ आचार्यौ आस्ताम्। चरकः आयुर्वेदस्य अङ्गानि अष्टौ अङ्गानि कायचिकित्सां शलाक्यं शल्यापहर्तृकं विषगरवैरोधिकोपशमनं भूतविद्यां कौमारभृत्यकं रसायनं बाजीकरणं च वर्णितवान्। सुश्रुतः सुश्रुतसंहितायां चतुर्विधान् रोगान् निर्दिशति। आगन्तुं शारीरं मानसं स्वाभाविकं च। सः नासायाः प्लास्टिक् सर्जरी विद्यामपि जानाति स्म। ऋग्वेदे नालिका शिशु जन्म विषये प्रतिपादनं वर्तते। टेस्ट ट्यूब बेबी। तत्र मित्रावरुणौ कुम्भे रासायनिकप्रक्रियया अगस्त्यं वसिष्ठं च कुम्भे जनयामासतुः इति तत्र चर्चा वर्तते। एवमेव अन्यानि ज्ञानानि सन्त्येव। पतञ्जलिः योगशास्त्रं षष्ठशताब्द्यां दानवराजस्य मयमतं वास्तुशास्त्रं बौधायनस्य शूल्यसूत्रं भारतीयं ज्यामितिशास्त्रम् उपदिशति। यत्र च चतुरस्रं त्रिभुजम् इत्यादिकं सः वर्णयति। कृषिपराशरः कृषिविज्ञानम्, ऐतिरेयब्राह्मणः भूगोलविज्ञानम्, आचार्यः कपिलः भूगर्भविज्ञानं, भगवद्गीता च जीवविज्ञानरहस्यम् उपदिशति। भरद्वाजमुनिः विमानशास्त्रे विमानविज्ञानम् उपदिशति। यन्त्रार्णवम् इति ग्रन्थः अभियन्त्रविज्ञानम् उपदिशति। एवमेव अस्माकं ये चत्वारः पुरुषार्थाः भवन्ति तेषामपि एकमेकं शास्त्रम् अस्माकं संस्कृतवाङ्मये निर्दिष्टम् अस्ति। स्मृतिग्रन्थाः धर्मशास्त्रं, कौटिल्यस्य अर्थशास्त्रं, पाश्चायनस्य कामशास्त्रं, तत्र भारतीयदर्शनं तत्र मोक्षशास्त्रं, मोक्षपुरुषार्थं। नारदः सङ्गीतगुरोः शिवात् सङ्गीतशास्त्रम् अधीतवान्। दामोदरः सङ्गीतरत्नाकरे सप्तस्वरान् षड्जं, ऋषभं, गान्धारं, मध्यमं, पञ्चमं, दैवतम् इति भवन्तः जानन्ति सप्तस्वरान्। एवमेव अद्यतनं युगं सङ्गणकयुगं वर्तते। तत्रापि संस्कृतभाषायाः महती गतिर्वर्तते इति इदानीन्तनं अनुसन्धानं प्रमाणयति। संस्कृतभाषा च तत्र विशिष्य पाणिनेः व्याकरणशास्त्रं च सङ्गणकविज्ञानम् उपकर्तुं शक्नोति इति तथ्यम् आगतं, प्रमाणितमपि। पाणिनेः अष्टाध्यायी सङ्गणकाय प्राकृतिकीं भाषां नेचुरल् लैंग्वेज दातुं समर्था अस्ति इति तथ्यम् इदानीं प्रमाणितं वर्तते। तर्हि इदानीं रसायनविज्ञानविषये मया वक्तव्यं। आदौ काचित् पृष्ठभूमिः इदानीं प्रस्तुता। तत्र आधुनिकरसायनविज्ञानविषये किञ्चित् उक्त्वा पुनः संस्कृतवाङ्मये रसायनविज्ञानस्य कीदृशी स्थितिः वर्तते संक्षेपेण विचारयिष्यामि। तथा मया पूर्वम् उक्तम्, अस्मिन् मे व्याख्याने रसायनविज्ञानस्य किमपि विश्लेषणं, संक्षिप्तं विश्लेषणम् अत्र प्रस्तुष्यते। रसायनविज्ञानस्य रसशास्त्रं, रसविद्या, रसवादश्चेति नामान्तराणि भवन्ति। आदौ तावत् आधुनिकरसायनविज्ञानविषये किञ्चित् उच्यते। आधुनिकरसायनविज्ञानं केमिस्ट्री इति नाम्ना परिचितं। केमिस्ट्री इति शब्दस्य उत्पत्तिः मिस्रदेशस्य केमी इति शब्दात् अजायत। प्रारम्भे इदं विज्ञानं केमी टेकिङ्ग् इति नाम्ना प्रचलितम् आसीत्, यत् कालान्तरे केमिस्ट्री इति अभवत्।
षोडशीं शताब्दीं यावत् ज्ञातम् अस्माकं पूर्वजैः यत् प्राचीनं रसायनविज्ञानसम्बन्धिज्ञानं आल्केमी सञ्चित्य इदं प्राथम्येन पेरासेल्सस् हेल्माण्ट् इत्येतौ द्वौ वैज्ञानिकौ एतद् विज्ञानं वैज्ञानिक एतस्मै विज्ञानाय वैज्ञानिकस्वरूपं प्रदातुं प्रयतितवन्तौ। तदनन्तरं प्रिस्ट्ले, स्टीले, लेबैसिस् प्रभृतयः वैज्ञानिकाः किमियागिरी अर्थात् रसायनसम्बन्धिज्ञानं रसायनविज्ञानमिति सङ्घोषितवन्तः। लेबासियस् नाम्ना वैज्ञानिकः आधुनिकरसायनविज्ञानस्य जन्मदाता मन्यते। कोल्वे, वेलर्, केकुले, पास्तूर् प्रभृति वैज्ञानिकानां कार्बनिक रसायन संदर्भे महद्योगदानं वर्तते। 20व्यां शताब्द्यां रसायन विज्ञानस्य अत्यधिक विकासः अजायत। एवं लार्डरदरफोर्ड, नील्स बोर, थॉमसन, सौडी, मैडम मेरी क्यूरी, आइंस्टाइन प्रभृतयः वैज्ञानिकाः रेडियोधर्मिता समस्थानिक परमाणु संरचना परमाणु ऊर्जादीनां संबंधे उल्लेखनीयैः अनुसंधानैः रसायन विज्ञानाय आधुनिकं स्वरूपं दत्तवन्तः। रसायन विज्ञानम् एकं प्रायोगिकं विज्ञानम् अस्ति। एतदन्तर्गतं द्रव्य संबंधे प्रायः अधोलिखितम् अध्ययनं विधीयते। द्रव्यं तदीयं संघटनं च, द्रव्य निर्माणकारकाणां सूक्ष्मकणानाम् अणूनां परमाणूनां च संरचना, द्रव्यस्य गुणधर्मैः आणविकसंरचनाभिश्च तदिह सम्बन्धः, उष्माणां विभिन्नानाम् ऊर्जाणां च द्रव्ये प्रभावः परिवर्तनं च, द्रव्ये भविष्यमाणेषु परिवर्तनेषु घोषिता उच्छरिता च ऊर्जा तत्स्वरूपं च, द्रव्येषु परस्परं संयोगकारणानि तन्नियमाश्च, यौगिकानां संश्लेषणं गुणधर्मौ तद् उपयोगिताश्च। एवमेव विषयाः तत्र रसायनविज्ञाने भवन्ति। इत्थं रसायनं नाम विज्ञानस्य या शाखा वर्तते तत्र पदार्थानां गुणसङ्घटनसंरचनादीनां तत्र भविष्यमाणानां परिवर्तनानां च विषये अध्ययनं क्रियते। वस्तुतः रसायनविज्ञानस्य सम्बन्धः पदार्थानाम् अध्ययने वर्तते। रसायनस्य प्रमुखाः शाखाः काश्चन भवन्ति। रसायनस्य असाधारणं विकासम् अधिकृत्य रसायनविज्ञानं नैकासु उपशाखासु विभक्तमस्ति। रसायनस्य प्रमुखाः शाखाः एताः भवन्ति: अकार्बनिकरसायनं, कार्बनिकरसायनं, भौतिकरसायनं, वैश्लेषिकरसायनं, औद्योगिकरसायनं, जैवरसायनं, कृषिरसायनं, पर्यावरणरसायनं च। एतद् अतिरिक्ताः काश्चन उपशाखाः अपि वर्तन्ते। भूमिरसायनं, खनिजरसायनं, खाद्यरसायनं, औषधिरसायनं, वैशिकरसायनं, अपराधरसायनं, अंतरिक्षरसायनं, युद्धरसायनं, नाभिकीयरसायनं च। रसचिकित्सा अपि प्रसिद्ध्यति। आयुर्वेदे रसचिकित्सायाः लेखः दृश्यते। भावमिश्रः स्वग्रन्थे भावप्रकाशे सर्वांगसुंदररस, चतुर्मुखरस, द्युतिकाग्ररस, प्रमृतसञ्जीवनी रस इत्येतेषां रसानां चर्चा तत्र भावमिश्रेण क्रियते। रसचिकित्सायाम् उपयुक्ताः केचन महत्त्वपूर्णाः रसाः एते भवन्ति। यथा कज्जली, रसकर्पूरं, रससिन्दूरं, तत्र आङ्ग्लनामानि अपि अत्र मया प्रदत्तानि, परन्तु समयाभावात् तत्र न पठ्यन्ते। पूटितलोहा, फेरिक ऑक्साइड, मारितताम्रं,
सल्फाइड ऑफ कपर, मारित सिसकम, ऑक्साइड ऑफ लेड, हरताल भस्म एवं तत्र भवन्ति। तत्र वेदेषु अपि रसायनविज्ञानं वर्तते एव। रसायनविकासस्य ऐतिह्यं वस्तुतः सभ्यतायाः विकासस्य इतिहासः वर्तते। रसायनविज्ञानक्षेत्रे आर्याणां महज्योगदानम् आसीत्, अस्ति च। प्राचीनायां भारतीयसभ्यतायां धातुकर्मवर्णादीनां ज्ञानं प्राचीनम् इति भारतीयाः वैज्ञानिकाः समीचीनतया जानन्ति स्म। वेदेषु रसायनविज्ञानसम्बद्धानि कानिचन महत्त्वपूर्णानि सूत्राणि प्राप्यन्ते। ऋग्वेदे सोमरसस्य उल्लेखः दृश्यते। सर्वेषु वेदेषु जलस्य महत्त्वं, जलस्य गुणाः, जलस्य भेदाः, जलस्य सृष्टिः, विविधाः धातवः, तन्मिश्रणं, लवणजलरत्नानां च औषधिरूपेण प्रयोगः सम्यक्तया तत्र वेदेषु द्रष्टुं शक्यते। अथर्ववेदस्य कथनम् अस्ति यत् जले अग्निः, ऑक्सीजन, सोमः हाइड्रोजन इति उभे तत्त्वे भवतः। हाइड्रोजन अत्र ऑक्सीजन मिश्रेण जलं भवति इति तत्र वेदेपि प्रमाणम् अस्ति। ऋग्वेदे वर्णनं प्राप्यते यत् जले वैश्वानरो अग्निर्वर्तते, अग्निसोमो बिभ्रति आपयुक्ताः। तत्र प्रमुखाः रसाचार्याः, प्राचीनाः रसाचार्याः इमे भवन्ति। रसशास्त्रेषु रसचिकित्सा, रसायनशाला, संस्कारजन्त्रादीनां विषये विवेचनं प्राप्यते। अत्र प्राचीनभारते सम्भूतानां प्रमुखाणां रसाचार्याणाम् एका परम्परा वर्तते, दीर्घा परम्परा। तेषाम् आचार्याणां कृतयः अपि प्रसिद्ध्यन्ति। नागार्जुनः, तस्य रसरत्नाकरः, भिक्षुगोविन्दः रसहृदयतन्त्रं, गोविन्दाचार्यः रससारः, काकचण्डेश्वरी मततन्त्रं, यशोधरः रसप्रकाशसुधाकरः, एवं वाग्भटः रसरत्नसमुच्चयः, ढुण्डुकनाथः रसेन्द्रचिन्तामणिः, गोपालकृष्णभट्टः रसेन्द्रसारसंग्रहः, प्राणनाथः रसप्रदीपः, सोमदेवः रसेन्द्रचूडामणिः रसपद्धतिश्च। तेषाम् आचार्याणां एताः कृतयः भवन्ति। इत्थम् अस्माकं सम्पूर्णं संस्कृतवाङ्मयम् अनेकैः रसशास्त्रैः परिपूर्णम् अस्ति। एवं प्रकारेण प्राचीनमिश्रदेशवासिनः, अरबदेशवासिनः, चीनदेशवासिनश्च रसायनविज्ञानविषये समीचीनतया जानन्ति स्म। मिश्रदेशीयानां वर्णरञ्जन, ईशनिर्माण, धातुनिष्कर्षणादीनां विषये महती प्रगतिरासीत्। एवमेव गोपथ ब्राह्मणे, जैमिनीय उपनिषद ब्राह्मणे, छान्दोग्योपनिषदि धातूनां योजनाय विधिरपि प्रदत्तो अस्ति। लवणेन सुवर्णं संदध्यात्, सुवर्णेन रजतं, रजतेन लोहं, लोहेन शीशम्, एवमेव तत्र क्रमः वर्तते। लवणेन सुवर्णं संदध्यात्, सुवर्णेन रजतं, रजतेन त्रपु, त्रपुणा शीशं, शीशेन लोहं, लोहेन दारु, दारुणा चर्म इति। दिल्ली प्रदेशस्य लौहस्तम्भः धातुसम्बन्धिनो ज्ञानस्य सर्वोत्कृष्टं प्रमाणं वर्तते। महर्षि कणादः डाल्टनस्य परमाणुवादात् सहस्रवर्षेभ्यः पूर्वं प्रतिपादितवान् यत् पदार्थाः अतीव सूक्ष्मकणैः निर्मिताः भवन्ति। रसशास्त्रेषु रसचिकित्सा, रसायनशाला, संस्कारजन्त्रादीनां विषये विवेचनं प्राप्यते। अत्र प्राचीनभारते सम्भूतानां प्रमुखाणां रसाचार्याणाम् एकं विवरणं मया इदानीमेव अत्र भवतां समक्षं प्रस्तुतम्। इत्थम् अस्माकं सम्पूर्णं मन्ये रिपिटेशन् जातं, एतत् स्लैड् एव रिपीट् अभवत्, तदेव क्लेशः भवति।
अस्तु। सुश्रुत चरक बाणभट्ट वृंद चक्रपाणि प्रभृतीनां ग्रंथकाराणां ग्रंथेभ्यः तस्य कालस्य रसायनस्य उच्चकोटेः ज्ञानं प्रकटीभवति। एतेषु ग्रंथेषु मर्करी, सिल्वर, गोल्ड, कापर, जिंक, लेड, टीन प्रभृतीनां धातूनां यौगिकनिर्माणस्य विस्तृतं विवेचनं समुपलभ्यते। रसायनज्ञस्य नागार्जुनस्य नाम रसायनविज्ञानक्षेत्रे विशेषण उल्लेखनीयम् अस्ति। एतस्य कालः अष्टमी नवमी वा शताब्दी स्वीक्रियते। विदर्भस्य ब्रह्मवेशियो नागार्जुनः बाल्यकाले एव मगधस्थिते बालेन्द्रविहारे बौद्धधर्मस्य दीक्षां गृहीत्वा बौद्धः अजायत। नालन्दायाम् आगतस्य कस्यचित् दुर्भिक्षस्य संदर्भे कस्माच्चित् तपस्विनोः नागार्जुनो रसायनविद्यां प्राप्तवान्। कस्माच्चिदेव तपस्विनः प्राप्तवान्, तस्य नाम अत्र प्राप्यते। तत्रैव आसौ सामान्येभ्यः धातुभ्यः स्वर्णनिर्माणं कथं क्रियते जनैः इति ज्ञातवान्। तत्पश्चात् अयं नागार्जुनः नालन्दायाः मुख्यः अधिष्ठाता अजायत। ख्यातिश्च एतस्य देशविदेशयोः प्रसृता अभवत्। वैज्ञानिको नागार्जुनः रसरत्नाकर, रसेन्द्रमंगल प्रभृति वैज्ञानिकग्रन्थान् विरचितवान्। रसरत्नाकरः संवादरूपेण लिखितः ग्रन्थः। अयं संवादश्च रत्नघोष बटदक्षिणी शालिवाहन भाण्डस्यानां नागार्जुनेन सह एतेषां संवादः भवति। नागार्जुनस्य पारदसम्बन्धी अनेन कृता। एतस्मिन् ग्रन्थे पारदस्य रञ्जनविधिः शुद्धीकरणविधिरपि प्रदत्तो अस्ति। एतस्यां शताब्द्यां रसार्णवनाम्ना एकः अपरः ग्रन्थः विरचितः, तत्र रसायनसम्बन्धिनो नैके विधयः प्रतिपादिताः सन्ति। सोमदेवकृतायां रसेन्द्रचूडामणिरिति रचनायां नैके रसायनप्रयोगाः वर्णिताः सन्ति। एतदतिरिक्ताः रसरत्नसमुच्चयः, रसेन्द्रसारसंग्रहः, रसेन्द्रचिन्तामणि, प्रायः एतेषां ग्रन्थानां नामानि मया पूर्वमेव उच्चारितानि। रसर्जलनिधिः, रसोपनिषत् इत्येते ग्रन्थाः रसायनसम्बन्धिनः भवन्ति। भारतीयरसग्रन्थेषु पारदः, अभ्रकादि महारसाः, उपरसाः, धातवः, कनकरजतादीनि लोहानि तथा एतेषां गुणलक्षणादीनि, तदुपलब्धिस्थानानि, प्रयोगशाला, तन्निर्माणं, शुद्धीकरणविधिः, सत्त्वपातनं, द्रवीकरणं, भस्मीकरणं, रसौषधिनिर्माणं, तत्सेवनविधिः, रससेवनविधिः, लोहभेदद्वारा सुवर्णनिर्माणं चेति नैके वैज्ञानिकाः अंशाः चर्चिताः वर्तन्ते। भारतीय रसायनग्रन्थेषु रसविवेचनं विशेषेण लभ्यते। रसः सर्वधातुं द्रवीकरोति, इत्यतः जरारोगमृत्युनिवारणार्थं रसशास्त्रम् उपयुज्यते। अतएव अस्य नाम रस इति प्रयुक्तं वर्तते। रसस्य परिभाषा रसरत्नसमुच्चये इत्थं प्राप्यते। रसनात् सर्वधातूनां रस इत्यभिधीयते, जरारुं मृत्युनाशाय रस्यते वा रसो मतः। जरा रोग मृत्यु नाशाय रसस्य उपयोगः भवति। रसशास्त्रं नाम देहधातुवादात्मक उभयहेतुकं स्वतन्त्रं शास्त्रं वर्तते। अर्थात् रसशास्त्रस्य मुख्यतया द्विविधम् उद्देश्यं भवति, देहभेदः, लोहभेदश्च। वेधनं नाम देहलोहयोः संस्कारविशेषः। वस्तुतः देहलोहयोः अष्टादश संस्काराः भवन्ति। योधनं, मर्दनं, मूर्छा, उत्थानं, तत्
रसरत्न आनन्दकन्दे कारिकाद्वयं वर्तते, तत् तां कारिकामेव पठामि, तत्र नामानि सन्ति, पुनरुक्तिः न भविष्यति। आनन्दकन्दे उच्यते अथादौ स्योदनं कर्म, द्वितीयं मर्दनं प्रिये, मूर्छां तृतीयमुत्थानं, चतुर्थं पातनं शिवे, पंचमं रोधनं, षष्ठं नियामं, सप्तमं स्मृतं, दीपनं चाष्टमं देवी, नवमं चानुवासनं, वेदनम् अष्टादश विधं भवति इति तत्र आनन्दकन्दे प्रमाणम् उपलभ्यते। रसशाला कथं भवति, रसशाला विषयेपि चर्चा वर्तते। तत्र रसशास्त्रप्रसङ्गे रसशालायाः महती आवश्यकता वर्तते। केमिकल् लेबोरेटरी, तत्र रसरत्नसमुच्चये रसशालायाः वर्णनं प्राप्यते। रसशालां प्रकुर्वीत सर्वबाधा विवर्जिते, सर्वौषधिमये देशे, रम्ये कूप समन्विते। ये लैबोरेटरी कैसे होना चाहिए? लैबोरेटरी इज टू बी एस्टैब्लिश्ड इन ए रीजन वेयर abounds in medicinal plants. तत्र सर्वौषधिमये देशे, तो औषधयः तत्र औषधानाम् उपलब्धिः तत्र भवेदेव। और रम्ये कूप समन्विते, the building should be well protected with high boundary walls. एवमेव तत्र अन्यत् वर्णनं वर्तते। यक्यत्रेख्य सहस्राख्य दिग्विभाग सुशोभने, नानोपकरणोपेतां प्रकारेण सुशोभितां, शालायाः पूर्वदिग्भागे स्थापयेद् रसवैरवं। कुत्र किं स्थापनीयमिति तत्र नियमः वर्तते। बह्निकर्माणि चाग्नेये, चाम्ये पाषाणकर्म च। तो स्टोन्स कहाँ रखना चाहिए, अग्नि कहाँ रहे, ये सब का अलग अलग वहाँ वर्णन है। मैं सोचता हूँ कि तो बहुत डिटेल में न करके रस संस्कार यन्त्राणि अपि भवन्ति। तत्र एकः दोलायन्त्रं, तिर्यक्पातनयन्त्रं, नाडिकायन्त्रं, कोष्ठीयन्त्रं, गर्भयन्त्रम्, अधःपातनयन्त्रं, जारणयन्त्रं च अन्यान्यपि यन्त्राणि तत्र सन्ति। किन्तु अत्र मया प्रामुख्येन कानिचन एव यन्त्राणि अत्र उल्लिखितानि, यथा दोलायन्त्रं द्रव्याणां शोधनार्थम् उपयुज्यते। दोलायन्त्रं द्रवद्रव्येण भाण्डस्य पूरितार्धोत्तरस्य च मुखस्योभयतः द्वारद्वयं कृत्वा प्रयत्नतः तयोस्तु निक्षिपेत् दण्डं, तन्मध्ये स्वेद्यपोट्टलिं प्रलम्ब्य सूत्रयोगेन स्वेदयच्च यथाविधिः। तत्र आधुनिक रसायनविज्ञाने तत्र एतेषां यन्त्राणां चित्राण्यपि सन्ति। मम एतत् आङ्ग्लभाषायां यत् निर्मितमासीत् तत्र पावर् पायिण्ट्, तत्र मया चित्राणि अपि योजितानि आसन्। इदानीम् अत्र न सन्ति। तिर्यक्पातनयन्त्रं, यन्त्रं तिर्यक्पातनविधौ रसग्रहणार्थम् उपयुज्यते। क्षिपेद्रसं घटे दीर्घे, नताधो नालसंयुते, तन्नालं निक्षिपेदन्य घटकुक्षन्तरे खलु, तत्र रुद्ध्वा मृधा सम्यक् बदने घटयोरधः, अधस्ताद् रसकुंभस्य ज्वालयेत् तीव्र पावकम। अब देखे होंगे अभी एक बड़ा कुपी सा होता है, फिर नीचे एक ऐसा पाइप लगा हुआ था ऐसे, और आग नीचे जलता है। तो तिर्यकपातन यंत्र आप देखे होंगे, तो डिस्टिलेशन के लिए होता है। तो इसके प्लेस द केमिकल in a vessel provided with a long tube immersed in an inclined position which enters. So the translation I have given here. Ipedrasam ghate dirghe natadho nala sanjute evam. भवन्तः जानन्ति। फ्लेम टेस्ट भवति। आवर्तमाने कनके पीतातारे सीताप्रभा, शुल्वे नीलनिभा तीक्ष्णे कृष्णवर्णा सुरेश्वरी, भंगे ज्वाला कपोताभा, नागे मल्यधुम्मुखा एवं रसार्णवे कारिकाः सन्ति। द कलर ऑफ द फ्लेम फॉर मेटल्स आर, अत्र के वर्णाः भवन्ति। गोल्ड येलो, सिल्वर व्हाइट, कॉपर ब्लू इत्येवं रट आयरन ब्लैक इति ये वर्णाः अत्र कारिकायाम् उक्ताः।
ते वर्णाः तत्र भवन्ति। अवर्तमाने कनके पिता तारे सीता प्रमा एवं तो फ्लेम टेस्ट मया कृतम्। इदानीं टाइप्स ऑफ मेटल्स सुवर्णं रजतं ताम्रं तीक्ष्णं भंगम भुजंगमं लोभं तु षड्विधं तच्च यथा पूर्वं तदक्षयं रसार्णवे वर्तते। गोल्ड सिल्वर कपर आयरन lead zinc, these are the 6 types of metals. So extraction of mercury तो औषधेर मर्दितस्य जंत्रस्थितस्य ऊर्ध्वम् अधश्च तिर्यक् निर्यातनं पातन संचमूकं भंगाहि संपर्कजकंचुकनं रसरत्न समुच्चय एतद् वर्तते। Sublimation is the process to remove the naga and banga doshas from parada. Parada, that is mercury. एवं लवण प्रकाराः अपि तत्र निर्दिष्टाः सन्ति। रसरत्न समुच्चये लवणानि षडुच्यन्ते सामुद्रं सैन्धवं बीडं तोर्वर्चलं रोमकं च चुल्लिका लवणं यथा तथा। 6 types of salts. सामुद्रम sea salt, सैंधवम rock salt, beadam the salt mixture which produces aqua region on heating, एवं सौर्वचलम रोमकम चुल्लिका लवणमपि वर्तते। salt formed in the earth chulli by burning wood एवं विधि वर्तते। लवण प्रकाराः तत्र सन्ति। The preparation of alkali and acids were produced and utilized for making medicines. Tam chikirsuh saradi girisanujam शुचिरूपेस्य प्रशस्ते अन्हि प्रशस्त देशजात एवं तत्र सुश्रुत संहितायां एतद् वचनं तत्र उपलभ्यते। मया न वक्तव्यं। विस्फोटक निर्माण विधि विस्फोटक इत्यस्य कृते अग्निचूर्णः इति शब्दस्य तत्र प्रयोगः लभ्यते। अङ्गारस्यैव गन्धस्य सुवर्चिर्लवणस्य च सुवर्चिलवणविषये इदानीं मया उक्तं। षड्विधलवणेषु एकं लवणं भवति सुवर्चिलवणम्। अङ्गारस्यैव गन्धस्य सुवर्चिलवणस्य च शिलाया हरितालस्य तथा शीशमलस्य च ईगुलस्य तथा कान्तरजसः कर्पूरस्य च जतोर्निल्याश्च सरल निर्यासस्य तथैव च समन्यूनाधिकैरंशैरग्निचूर्णान्यनेकशः कल्पयन्ति च तद्विद्याः चन्द्रिका भातिमन्ति च। एवं explosives can be manufactured by mixing these elements, these materials in varying amounts. समन्यूनाधिकैः अंशैः अंगार दुर्वचि लवणं शीला हरिताल शीशमल यन्मया उक्तम् इदानीं कारिकां मुखेन तदेव। गन पाउडर इत्यस्य विषये चर्चा वर्तते। इलेक्ट्रोकेमिस्ट्री महर्षि अगस्त्य wrote Agastya Samhita approximately 7,000 years ago. There he outlines the process for creating an electric battery. मया पूर्वम् उक्तम् अगस्त्य बैटरी इति प्रसिद्धं। प्रथमं बैटरी भवति अगस्त्य बैटरी with copper as cathode and zinc amangalam as the anode. वस्तुतः अहं तत् टेक्निकल यद् पदार्थाः भवन्ति तद्विषये बहु न जानामि। तत्र उत्साहेन मया एतत् नाडिकयन्त्रं परिश्रुताम्बुनिर्माणे उपयुज्यते। घटे तु चुल्लिका संस्थे निक्षिपेत सलिलादिकम् अधोमुखं घटे त्वन्यं मुखे तस्य निधापयेत् एवं तत्र वर्तते। कोष्ठीयन्त्रं धातु सत्व निपातार्थम् उपयुज्यते। तत्र षोडशाङ्गुलविस्तीर्णां हस्तमात्रायासु वा धातुसत्व निपातार्थं कोष्ठिका परिकीर्तिता। वंशखादिनमाधुक बदरी दारुसंभवैः
परिपूर्णं दृढाङ्गारै अधोवातेन कोष्टके भस्त्रया चान्तरमार्गेण ज्वालयच्च हुतासनम्. A furnace having the width of 16 cubits and length of height of 18 inches and uniform on all sides is called कोष्ठीयन्त्रम्. तस्य अनुवादः या कारिका इदानीं मया उक्ता. This apparatus is used for extracting pure metal content from the ores and minerals. एवं कोष्ठीयन्त्रस्य अन्यः विधिः अपि अन्यस्मिन् ग्रन्थे प्रदत्तो अस्ति. जारणयन्त्रं गन्धकग्रासने उपयुज्यते. यत्र ये श्लोकाः अत्र उल्लिखिताः ते इदानीं न पठ्यन्ते समयाभावात्. तत् ग्रासनं रसस्य गन्धकभक्षणं ग्रासनमिति कथ्यते. रसजलनिधौ चतुर्थाध्याये तस्य निरूपणम् उपलभ्यते. तुल्यतु गन्धके जीर्णे शुद्धात् शतगुणो रसः द्विगुणे गन्धके जीर्णे सर्वकुष्ठहरः परः एवं वर्तते. त्रिगुणे गन्धके जीर्णे सर्वजीवभाविनाशनः. एवं पाठः न क्रियते. रसरत्नसमुच्चये पारदपीष्टिकायाः भस्मीकरणविषये लेखः प्राप्यते. पारदपीष्टिका गर्भजन्त्रेण भस्म क्रियते. गर्भजन्त्रं विव्रियते पीष्टिका भस्मकारकं. चतुरङ्गुलिदीर्घां तु त्र्यङ्गुलो निमितविस्तराम् एवं वर्तते. मृण्मयं सुदृढां मूषां वर्तुलं कारयन्मुखं लोहस्य विंशतिर्भागः भाग एकस्तु उग्गलोः. भवन्तः एव अध्ययनं कृत्वा सर्वं ज्ञास्यन्ति. मया कश्चन अत्र दिङ्मात्रं मया अत्र उदाह्रियते. भवतां तत्र आग्रहः भवेत् एतस्मिन् विषये शोधं कर्तुं. एष एव मम सङ्कल्पः. भवन्तः अध्ययनं करिष्यन्ति इति किञ्चित् प्रेरयितुं मया एवम् उच्यते. मया रसायनशास्त्रं बहु न ज्ञायते. तथापि यत्किञ्चित् ज्ञायते तदनुसारं किञ्चित् भवतः मह्यं मया प्रस्तुतं. पारदस्य भेदाः अपि तत्र वर्तन्ते. एतस्मिन् शास्त्रे रसस्यैव प्राधान्यात् अस्य शास्त्रस्य नाम रसशास्त्रमिति प्रसिद्धम् अभवत्. एतस्मिन् ग्रन्थे पारदस्य रसेन्द्रः सूतः पारदः मिश्रकश्चेति पञ्चभेदाः स्वीकृताः भवन्ति. पारदस्य पञ्चभेदाः भवन्ति. रसो रसेन्द्रसूतश्च पारदो मिश्रकस्ततः इति पञ्चविधो जातः क्षेत्रभेदेन सम्भुजः. एतस्मिन् शास्त्रे रसस्यैव प्राधान्यात् अस्य शास्त्रस्य नाम रसशास्त्रमिति प्रसिद्धम् अभवत्. रसरत्नसमुच्चये पारदस्य ये भेदाः मया उक्ताः ते भेदाः तत्र वर्तन्ते. पारदस्य वर्णाः कथं भवन्ति इति तद्विषये रसजलनिधिरिति ग्रन्थे उल्लेखः प्राप्यते. क्षेत्रभेदेन विज्ञेयं शिववीर्यं चतुर्विधं श्वेतं रक्तं तथा पीतं कृष्णं तत्तु भवेत् क्रमात्. वर्णाः एते भवन्ति. पारदस्य प्रयोगः कस्मिन् कार्ये क्रियते इत्यपि तत्र निर्दिष्टं वर्तते. श्वेतं षष्ठं रुजां नाशे श्वेतं षष्ठं. रक्तं कीलरसायने धातुवादे तु तत्पीतं के गतौ कृष्णमेव च. महारसाः उपरसाः तत्र वर्णिताः सन्ति. अनेकेषां रसानां धातूनाम् उत्पत्तिविषयेपि तत्र चर्चा वर्तते. हेमाद्याः सूर्यसन्तप्ताः स्रवन्ति गिरिधातवः दत्वाभं मृदुमत्स्नाभं जन्मलतच्छिलाजतुः. सुवर्णनिर्माणविज्ञानं तत्र निर्दिष्टमस्ति. रसरत्नसमुच्चये सुवर्णनिर्माणविज्ञानविषयेपि चर्चा समुपलभ्यते. नागार्जुनविलिखिते रसरत्नाकरे एकम् उदाहरणं द्रष्टव्यमस्ति. किमत्र चित्रं यदि पित्तगन्धकं पलाशनिर्यासरसेन शोधितः आरण्यकैरुत्पलकैस्तु पाचितः करोति तारं त्रिपुटेन काञ्चनं. जनेन केनचित् पीतो गन्धकः पलाशनिर्यासरसेन शोधयित्वा आरण्यकैः उत्पलकैः तत्पच्यताम्. एतदनन्तरं तत्प्रयोगेण रजतेन सुवर्णं निर्मातुं शक्यते इति तत्र चर्चा वर्तते. सुवर्णनिर्माणोपायाः अपि तत्र अभिलाषितार्थचिन्तामणौ रसजलनिधौ सुवर्णनिर्माणस्य उपदेशाः वर्तन्ते. उपायाः निर्दिष्टाः वर्तन्ते. यथा
तिलाचतुष्कं गन्धसो काचकुप्यां सुवर्णकृत् तिलालायः कृतोजोगः कटिका लवणादि। मन्ये समयः जातः। धातु भेदविधिश्च तत्र वर्तते। धातूनां भेदविधिः रसरत्नाकरे वर्णितो अस्ति। तत्र पद्यानि मया उद्धृतानि अत्र, परन्तु समयाभावात् यते रसरत्नचमये लेपभेदः, खेपभेदः, कुन्दभेदः, शब्दभेदश्चित्यादयः भेदाः विख्याताः सन्ति। रसरत्नसमुच्चये लेपभेदस्य विषये तत्थं वर्णनं प्राप्यते। लेपेन कृते लोहं स्वर्णं वा रजतं यथा लेपभेदः सविज्ञेयः। एवम् अग्रे रत्नद्रवीकरणविधिः, धातुद्रवीकरणविधिः तत्र दृश्यते। रत्नानां द्रवीकरणविधिः रसरत्नाकरे, धातूनां द्रवीकरणविधिः रसरत्नसमुच्चये निरूपितो अस्ति। एतस्मिन् ग्रन्थे वज्रद्रावणोपायः इत्थं निरूपितो अस्ति। वज्रबल्यन्तरस्थं च कृत्वा वज्रं निरोधयेत् आम्लभाण्डगतं स्वेद्यं सप्ताहात् प्रपदां भजते। एवं लोहप्रकाराः तत्र निर्दिष्टाः सन्ति। रसरत्नसमुच्चये लोहस्य विभिन्नाः प्रकाराः भवन्ति। मुण्डं, तीक्ष्णं च कान्तं च त्रिप्रकारं मया श्रुतम्। ये 3 प्रकार के हैं। फिर जो मुंड है उसका भी 3 प्रकार है। मृदुकुंडम कड़ारम च त्रिविधम मुंडम उच्यते। फिर इसके मुंडलोह का भी कितना प्रकार है? हाँ, तीक्ष्ण लोह इसका 6 प्रकार है। रामकम चुंबकम चैव कर्षकम द्रावकम तथा एतत् चतुर्विधम कांतम और रोमकांतम च पंचमम। फिर कांत लोह का भी 5 प्रकार है। इस प्रकार तो आयरन के विषय में, स्टील के विषय में, कॉपर के विषय में और मेटालर्जी के विषय में जो कहते हैं धातु कर्म या धातु शोधनम, तद विषय भी मया मिश्रीकृत्य एव प्रस्तुतिः कृता। क्वचित् रसशास्त्र विषये, क्वचित् धातु कर्म विषये अपि मया काचन चर्चा कृता। अतः एव तत्र मुषा उष्णाति दोषान् मुषा या सा मुषेति निगद्यते। तत् क्रूशिबल, ब्रास, आयरन, टीन एतद्विषये, एक्सट्रैक्टिंग प्योर मेटल तद्विषये, एवं किम किम लॉस ड्यूरिंग हीटिंग। अब जो हीट जब हीट करते हैं तो कितना किसमें लॉस होता है क्या ये दिया है। अग्नौ सुवर्णम अक्षीणम रजते द्विफलम सते अष्टौ त्रपुणी शीशे च ताम्रे पंच दशायसी। जब इसको हीट करेंगे तो सोने में तो कोई भार कम नहीं होगा। अग्नौ सुवर्णम अक्षीणम, कोई क्षीण नहीं होगा। और फॉर सिल्वर 2%, टिन 8%, लीड 5%, कॉपर 5%, आयरन 10%। इतना भार कम होगा अगर आप इसको हीट करेंगे। इस विषय में वो याज्ञवल्क्य के स्मृति में ये श्लोक हमने यहाँ उद्धृत किया है। तो टाइप्स ऑफ गोल्ड भी है। रसजम क्षेत्रजम चैव लोहशंक रजम तथा त्रिविधम जायते हेम चतुर्थम नोपलभ्यते। 3 प्रकार की ही सोने हैं, चौथा प्रकार है ही नहीं, ऐसा वहाँ रसार्णव में कहा जाता है। गोल्ड माइनिंग बाय आंट्स तद्वै पिपीलिका नाम उद्धृतं यत् पिपीलिकैः तद्रूपं द्रोणमेयं बहुलिखितमस्ति, अतएव किञ्चिदेव वस्तु। अस्तु, कांस्यं, क्वालिटी ऑफ ब्रास एवं सर्वं वर्तते। तो केवलं वाक्यद्वयेन उपसंहारं कृत्वा विरमामि। अत्र मया व्याख्याने संस्कृतवाङ्मये रसायनविज्ञानम् इति विषयम् अधिकृत्य चर्चा कृता, परन्तु विषयेऽस्मिन् सामग्रिकं तुलनात्मकं च अध्ययनम् इदानीं अपेक्ष्यते। अतः सन्दर्भेऽस्मिन् आधुनिकवैज्ञानिकैः प्रवर्तितां सरणिम् अनुसृत्य संस्कृतवाङ्मये निहितस्य रसायनविज्ञानस्य सामग्रिकं परिशीलनम् आवश्यकम्। मया एतद्विषये अन्यदपि किञ्चित् लिखितम्, आङ्ग्लभाषायामपि किञ्चित् लिखितं। तत्र वस्तुतः त्वरया सर्वम् अत्र योजयितुं किम् उपसंहर्तुं न शक्तवान् एवमेव उक्त्वा विरमामि। धन्यवादः अध्यक्षमहोदयेभ्यः, मञ्चे उपस्थितेभ्यः सर्वेभ्यः, उपमञ्चं विराजमानेभ्यः सर्वेभ्यः दास
प्रमुखेभ्यः सर्वेभ्यः अग्रेजेभ्यः सुहृद्भ्यः अनुजेभ्यश्च शोधछात्रेभ्यः प्रणम्य विरमामि विस्तरात्। धन्यवादः। प्रकृतौ विद्यमान रसानां ग्रहणमेव रसायनशास्त्रम् इति तेषां भाषणे उक्तवन्तः। तत्र यद् गृहीतं वर्तते रसं तत्र विभिन्नरूपादिकं तत्र भवति। चूर्णमिति, घनमिति, जलरूपमिति, तथा वायुरूपमिति तथा भवति। तेषां मिश्रणमेव मिश्रणे विद्यमानविकासानाम् अधिकृत्य एव एतेषां कुञ्चिकाभाषणम् आसीत्। अतः तेभ्यः भूयो भूयो धन्यवादान् व्याहरामि। धन्यवादः महोदयः। अधुना अस्मिन् सत्रे सत्राध्यक्षरूपेण समागतेभ्यः आचार्य वी.एस्. विष्णुभट्टाचार्युलु महोदयेभ्यः अध्यक्षभाषणेन अस्मान् अनुगृह्णन्तु इति प्रार्थ्यते। नमः सदसे नमः सदसस्पतये। संस्कृतशास्त्रेषु पाण्डुलिप्यध्ययनेषु च समकालिकशास्त्रप्रवृत्तयः इत्यस्मिन् विषयमधिकृत्य त्रिदिवसीयसङ्गोष्ठ्याम् अस्याम् अद्य कुञ्चिकाभाषणे आचार्याः वनमालै बिस्वाल् महाभागाः संकायप्रमुखाः ज्ञानं विज्ञानं संज्ञानम् इति विषयमधिकृत्य ऋग्वेदकालादारभ्य आधुनिककालपर्यन्तं यद् विषयमधिकृत्य तत्सर्वं प्रस्तुतवन्तः। तत्र योगविषयमधिकृत्य, वास्तुशास्त्रमधिकृत्य, शुल्बशास्त्रमधिकृत्य, विमानशास्त्रमधिकृत्य सर्वं तत्र प्रमाणरूपेण यत्र यत्र ये श्लोकाः सन्ति तान् सर्वान् तत्र प्रदर्शितवन्तः। बहु परिशोधनं कृत्वा तत्र प्रदर्शितवन्तः। तत्रापि प्रधानतया रसायनविज्ञानम् इति विषयमधिकृत्य सुष्ठु प्रतिपादितवन्तः। मम शास्त्रम् आगमशास्त्रम्, आगमशास्त्रे अपि रसायनविज्ञानमस्ति। तत्र अधुना अहम् आचार्य सी.एच्.पी. सत्यनारायण महोदयं सम्प्रार्थये। आचार्य बिस्वाल् महोदयान् सम्मानयतु। आचार्य सत्यनारायण महोदयमेव सम्प्रार्थये अध्यक्षपादानामपि सम्माननं। सहाय श्रीकृष्ण रुयीदास महोदयन् प्रार्थयामि। भवन्तः अधुना डॉक्टर यशस्वी महोदयान् सम्मानयन्तु इति।